श्रीगणेशाय नमः। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दान धर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ श्री सुदर्शन स्तोत्रम्। श्रीमन्नारायणं देवं ब्रह्मरुद्रादिवन्दितं सर्वलोकनियन्तारं नमामि पुरुषोत्तमं। श्रीमद्रामानुजाचार्य पौत्रस्तत्पादसंश्रितः श्रीरङ्गार्यगुरोः पुत्रः श्रीरामभयदेशिकः श्रीवाधूलकुलोद्भूतस्तपचक्रविधायकं स्तोत्रं सौदर्शनं चक्रे वेदवेदान्तगोचरं पवित्रं च इति प्रोक्तं वेदेषु त्रिषु च स्थितं। लोकस्य द्वारमित्येतद् वाक्यं तत्रैव चोदितं चमूषु चेति यद्वाक्यं तत्रोक्तं ऋचिसाम्नि च। मैत्रावरुणशाखायां पठ्यते सुमहात्मभिः चक्रं बिभर्ति त्रिग्वेदे खिले सम्यक् प्रकीर्तितम्। अथर्वणोपनिषदि हेभिर्वयमिति स्मृतं ऋषिपौष्कलशाखायां प्रतिविष्णो इति ऋतं। धृतोर्ध्वपुण्ड्रमिति यत् अथ शाखोदितं हि तत् दक्षिणे त्विति यद्वाक्यं महोपनिषदि स्थितं। वषट् इति च यद्वाक्यं कठवल्यां तदीरितं। तापनीये तु तं प्राप्तम् इति मन्त्रमुदाहृतं। यज्ञोपवीतीत्यारभ्य ये वा शून्यं त इत्यपि सुदर्शनोपनिषदि वेदविद्भिस्तु पठ्यते। तस्माद् ब्रह्मणवाक्यं तु श्वेताश्वतरचोदितं तत्रोपवीतादिपञ्च कथ्यते सुमहात्मभिः। कात्यायनेति होवाचेति एवं शतपथेरितं तत्रैव कथितं चक्रं द्विभुजे धार्यमित्यपि। तत्रैव 10 पर्यायैः कथितं चक्रधारणं। देवास इति वाक्यं च तत्रैव परिकथ्यते। विवस्वत इति हेतद् वाक्यं तत्रैव संस्थितं। चक्रमादा इति वाक्यं स्थितं यद् अथर्वणे तथैव पाञ्चजन्यं च पठ्यते वेदवित्तमैः। अग्निनेति तथा वाक्यं तत्रैव परिपठ्यते। इत्येवं तप्तचक्रस्य धारणं श्रुतिचोदितं। तस्मात् सर्वप्रयत्नेन
धार्यं मोक्षफलेप्सुभिः ब्रह्मचारी गृहीवान् प्रस्थ इत्याश्रमैस्तथा ब्राह्मणैः क्षत्रियैर्वैश्यैः शूद्रैश्चापि तथा परैः अनुलोमैर्विलोमैश्च भक्तिश्रद्धासमन्वितैः सुवासिनीभिर्नारीभिर्विधवाभिस्तथैव च विष्णोः सुदर्शनं धार्यं वेदवेदान्तगोचरम् इति सौदर्शनं स्तोत्रम् अकरोत् रामदेशिकः। अथ श्री कार्तवीर्य द्वादशनाम स्तोत्रम्। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यः खलद्वेषी कृतवीर्यसुतो बली सहस्रबाहुः शत्रुघ्नो रक्तवासाधनुर्धरः रक्तगन्धो रक्तमाल्यो राजा स्मतुरभीष्टदः। द्वादशैतानि नामानि कार्तवीर्यस्य यः पठेत् सम्पदस्तत्र जायन्ते जनस्तत्र वशं गतः आनयत्याशु दूरस्थं क्षेमलाभयुतं प्रियं सहस्रबाहुशसरं महितं सचापं रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेत् महाबलविजृम्भितं कार्तवीर्यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्यश्चार्जुनः कृतवीर्यवान् हैहयाधिपतेः स्तोत्रं सहस्रावृत्तिकारितं वाञ्छितार्थप्रदं नृणां स्वराज्यं सुकृतं यदि। अथ सन्तानगोपाल मन्त्रः। ॐ देवकीसुत गोविन्द वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। अथ श्री लक्ष्म्यष्टकम्। यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु। यानादिकालतो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मी प्रसीदतु। देशतः कालतश्चैव समव्याप्ता च तेन या तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु। विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु। अनालोच्यापि यज्ञानमीशादन्यत्र सर्वदा समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु। अभीष्टदाने भक्तानां कल्पवृक्षायिता तु या सा लक्ष्मीर्मे ददात्विष्टं ऋजुसङ्घसमर्चिता। एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादि लभते सर्वान् कामान् वाप्नुयात्। वैष्णवेभ्यः प्रदातव्यम् एतत् स्तोत्रं प्रयत्नतः। अवैष्णवाय यो दद्यात् मोहात् स ब्रह्महा भवेत्। श्रीवासुदेवार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द
भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे अथ श्री सुदर्शन स्तोत्र श्रीमन्नारायणं देवं ब्रह्मरुद्रादिवन्दितं सर्वलोकनियन्तारं नमामि पुरुषोत्तमं श्रीमद्रामानुजाचार्य पौत्रस्तत्पादसंश्रितः श्रीरङ्गार्यगुरोः पुत्रः श्रीरामभयदेशिकः श्रीवाधूलकुलोद्भूतस्तपचक्रविधायकं स्तोत्रं सौदर्शनं चक्रे वेदवेदान्तगोचरं पवित्रं च इति प्रोक्तं वेदेषु त्रिषु च स्थितं लोकस्य द्वारमित्येतद् वाक्यं तत्रैव चोदितं चमूषु चेति यद्वाक्यं तत्रोक्तं ऋचिसाम्नि च मैत्रावरुणशाखायां पठ्यते सुमहात्मभिः चक्रं बिभर्ति त्रिग्वेदे खिले सम्यक् प्रकीर्तितम् अथर्वणोपनिषदि हेभिर्वयमिति स्मृतं ऋषिपौष्कलशाखायां प्रतिविष्णो इति ऋतं धृतोर्ध्वपुण्ड्रमिति यत् अथ शाखोदितं हि तत् दक्षिणे त्विति यद्वाक्यं महोपनिषदि स्थितं वषट् इति च यद्वाक्यं कठवल्यां तदीरितं तापनीये तु तं प्राप्तम् इति मन्त्रमुदाहृतं यज्ञोपवीतीत्यारभ्य ये वा शून्यं त इत्यपि सुदर्शनोपनिषदि वेदविद्भिस्तु पठ्यते तस्माद् ब्रह्मणवाक्यं तु श्वेताश्वतरचोदितं तत्रोपवीतादिपञ्च कथ्यते सुमहात्मभिः कात्यायनेति होवाचेति एवं शतपथेरितं तत्रैव कथितं चक्रं द्विभुजे धार्यमित्यपि तत्रैव 10 पर्यायैः कथितं चक्रधारणं देवास इति वाक्यं च तत्रैव परिकथ्यते विवस्वत इति हेतत् वाक्यं तत्रैव संस्थितं चक्रमादा इति वाक्यं स्थितं यद् अथर्वणे तथैव पाञ्चजन्यं च पठ्यते वेदवित्तमैः अग्निनेति तथा वाक्यं तत्रैव परिपठ्यते इत्येवं तप्तचक्रस्य धारणं श्रुतिचोदितं तस्मात् सर्वप्रयत्नेन धार्यं मोक्षफलेप्सुभिः ब्रह्मचारी गृहीवान् प्रस्थ इत्याश्रमैस्तथा ब्राह्मणैः क्षत्रियैर्वैश्यैः शूद्रैश्चापि तथा परैः अनुलोमैर्विलोमैश्च भक्तिश्रद्धासमन्वितैः सुवासिनीभिर्नारीभिर्
विधवाभिस्तथैव च विष्णोः सुदर्शनं धार्यं वेदवेदान्तगोचरम् इति सौदर्शनं स्तोत्रम् अकरोद् रामदेशिकः। अथ श्री कार्तवीर्य द्वादशनाम स्तोत्रम्। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यः खलद्वेषी कृतवीर्यसुतो बली सहस्रबाहुः शत्रुघ्नो रक्तवासाधनुर्धरः रक्तगन्धो रक्तमाल्यो राजा स्मतुरभीष्टदः। द्वादशैतानि नामानि कार्तवीर्यस्य यः पठेत् सम्पदस्तत्र जायन्ते जनस्तत्र वशं गतः आनयत्याशु दूरस्थं क्षेमलाभयुतं प्रियं सहस्रबाहुशसरं महितं सचापं रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेत् महाबलविजृम्भितं कार्तवीर्यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्यश्चार्जुनः कृतवीर्यवान् हैहयाधिपतेः स्तोत्रं सहस्रावृत्तिकारितं वाञ्छितार्थप्रदं नृणां स्वराज्यं सुकृतं यदि। अथ सन्तानगोपाल मन्त्रः। ॐ देवकीसुत गोविन्द वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। अथ श्री लक्ष्म्यष्टकम्। यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु। यानादिकालतो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मी प्रसीदतु। देशतः कालतश्चैव समव्याप्ता च तेन या तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु। विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु। अनालोच्यापि यज्ञानमीशादन्यत्र सर्वदा समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु। अभीष्टदाने भक्तानां कल्पवृक्षा इतातुया सा लक्ष्मीर्मे ददात्विष्टं ऋजुसङ्घसमर्चिता। एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादि लभते सर्वान् कामान् वाप्नुयात्। वैष्णवेभ्यः प्रदातव्यम् एतत् स्तोत्रं प्रयत्नतः। अवैष्णवाय यो दद्यात् मोहात् स ब्रह्महा भवेत्। श्रीवासुदेवार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ
निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे अथ श्री सुदर्शन स्तोत्र श्रीमन्नारायणं देवं ब्रह्मरुद्रादिवन्दितं सर्वलोकनियन्तारं नमामि पुरुषोत्तमं श्रीमद्रामानुजाचार्य पौत्रस्तत्पादसंश्रितः श्रीरङ्गार्यगुरोः पुत्रः श्रीरामभयदेशिकः श्रीवाधूलकुलोद्भूतस्तपचक्रविधायकं स्तोत्रं सौदर्शनं चक्रे वेदवेदान्तगोचरं पवित्रं च इति प्रोक्तं वेदेषु त्रिषु च स्थितं लोकस्य द्वारमित्येतद् वाक्यं तत्रैव चोदितं चमूषु चेति यद्वाक्यं तत्रोक्तमृचिसाम्नि च मैत्रावरुणशाखायां पठ्यते सुमहात्मभिः चक्रं बिभर्ति ऋग्वेदे खिले सम्यक् प्रकीर्तितम् अथर्वणोपनिषदि हेभिर्वयमिति स्मृतं ऋषिपौष्कलशाखायां प्रतिविष्णो इति ऋतं धृतोर्ध्वपुण्ड्रमिति यत् अथ शाखोदितं हि तत् दक्षिणे त्विति यद्वाक्यं महोपनिषदि स्थितं वषट् इति च यद्वाक्यं कठवल्यां तदीरितं तापनीये तु तं प्राप्तम् इति मन्त्रमुदाहृतं यज्ञोपवीतीत्यारभ्य ये वा शून्यं त इत्यपि सुदर्शनोपनिषदि वेदविद्भिस्तु पठ्यते तस्मात् ब्रह्मणवाक्यं तु श्वेताश्वतरचोदितं तत्रोपवीतादिपञ्च कथ्यते सुमहात्मभिः कात्यायनेति होवाचेति एवं शतपथेरितं तत्रैव कथितं चक्रं द्विभुजे धार्यमित्यपि तत्रैव 10 पर्यायैः कथितं चक्रधारणं देवास इति वाक्यं च तत्रैव परिकथ्यते विवस्वत इति हेतत् वाक्यं तत्रैव संस्थितं चक्रमादा इति वाक्यं स्थितं यद् अथर्वणे तथैव पाञ्चजन्यं च पठ्यते वेदवित्तमैः अग्निनेति तथा वाक्यं तत्रैव परिपठ्यते इत्येवं तप्तचक्रस्य धारणं श्रुतिचोदितं तस्मात् सर्वप्रयत्नेन धार्यं मोक्षफलेप्सुभिः ब्रह्मचारी गृहीवान् प्रस्थ इत्याश्रमैस्तथा ब्राह्मणैः क्षत्रियैर्वैश्यैः शूद्रैश्चापि तथा परैः अनुलोमैर्विलोमैश्च भक्तिश्रद्धासमन्वितैः सुवासिनीभिर्नारीभिर्विधवाभिस्तथैव च विष्णोः सुदर्शनं धार्यं वेदवेदान्तगोचरम् इति सौदर्शनं स्तोत्रम् अकरोद् रामदेशिकः अथ श्री कार्तवीर्य 12 नाम स्तोत्रम् कार्तवीर्यार्जुनो नाम
राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यः खलद्वेषी कृतवीर्यसुतो बली सहस्रबाहुः शत्रुघ्नो रक्तवासाधनुर्धरः रक्तगन्धो रक्तमाल्यो राजा स्मतुरभीष्टदः। द्वादशैतानि नामानि कार्तवीर्यस्य यः पठेत् सम्पदस्तत्र जायन्ते जनस्तत्र वशं गतः। आनयत्याशु दूरस्थं क्षेमलाभयुतं प्रियं सहस्रबाहुशसरं महितं सचापं रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेत् महाबलविजृम्भितं कार्तवीर्यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्यश्चार्जुनः कृतवीर्यवान् हैहयाधिपतेः स्तोत्रं सहस्रावृत्तिकारितं वाञ्छितार्थप्रदं नृणां स्वराज्यं सुकृतं यदि। अथ सन्तानगोपाल मन्त्रः। ॐ देवकीसुत गोविन्द वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। अथ श्रीलक्ष्म्यष्टकम्। यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु। यानादिकालतो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मी प्रसीदतु। देशतः कालतश्चैव समव्याप्ता च तेन या तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु। विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु। अनालोच्यापि यज्ञानमीशादन्यत्र सर्वदा समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु। अभीष्टदाने भक्तानां कल्पवृक्षायिता तु या सा लक्ष्मीर्मे ददात्विष्टं ऋजुसङ्घसमर्चिता। एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादि लभते सर्वान् कामान् वाप्नुयात्। वैष्णवेभ्यः प्रदातव्यम् एतत् स्तोत्रं प्रयत्नतः। अवैष्णवाय यो दद्यात् मोहात् स ब्रह्महा भवेत्। श्रीवासुदेवार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः
सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ श्री सुदर्शन स्तोत्र। श्रीमन्नारायणं देवं ब्रह्मरुद्रादिवन्दितं सर्वलोकनियन्तारं नमामि पुरुषोत्तमं श्रीमद्रामानुजाचार्य पौत्रस्तत्पादसंश्रितः श्रीरङ्गार्यगुरोः पुत्रः श्रीरामभयदेशिकः श्रीवाधूलकुलोद्भूतस्तपचक्रविधायकं स्तोत्रं सौदर्शनं चक्रे वेदवेदान्तगोचरं पवित्रं च इति प्रोक्तं वेदेषु त्रिषु च स्थितं लोकस्य द्वारमित्येतद् वाक्यं तत्रैव चोदितं चमूषु चेति यद्वाक्यं तत्रोक्तं ऋचिसाम्नि च मैत्रावरुणशाखायां पठ्यते सुमहात्मभिः चक्रं बिभर्ति त्रिग्वेदे खिले सम्यक् प्रकीर्तितम् अथर्वणोपनिषदि हेभिर्वयमिति स्मृतं ऋषिपौष्कलशाखायां प्रतिविष्णो इति ऋतं धृतोर्ध्वपुण्ड्रमिति यत् अथ शाखोदितं हि तत् दक्षिणे त्विति यद्वाक्यं महोपनिषदि स्थितं वषट् इति च यद्वाक्यं कठवल्यां तदीरितं तापनीये तु तं प्राप्तम् इति मन्त्रमुदाहृतं यज्ञोपवीतीत्यारभ्य ये वा शून्यं त इत्यपि सुदर्शनोपनिषदि वेदविद्भिस्तु पठ्यते तस्माद् ब्रह्मणवाक्यं तु श्वेताश्वतरचोदितं तत्रोपवीतादिपञ्च कथ्यते सुमहात्मभिः कात्यायनेति होवाचेति एवं शतपथेरितं तत्रैव कथितं चक्रं द्विभुजे धार्यमित्यपि तत्रैव 10 पर्यायैः कथितं चक्रधारणं देवास इति वाक्यं च तत्रैव परिकथ्यते विवस्वत इति हेतत् वाक्यं तत्रैव संस्थितं चक्रमादा इति वाक्यं स्थितं यद् अथर्वणे तथैव पाञ्चजन्यं च पठ्यते वेदवित्तमैः अग्निनेति तथा वाक्यं तत्रैव परिपठ्यते इत्येवं तप्तचक्रस्य धारणं श्रुतिचोदितं तस्मात् सर्वप्रयत्नेन धार्यं मोक्षफलेप्सुभिः ब्रह्मचारी गृहीवान् प्रस्थ इत्याश्रमैस्तथा ब्राह्मणैः क्षत्रियैर्वैश्यैः शूद्रैश्चापि तथा परैः अनुलोमैर्विलोमैश्च भक्तिश्रद्धासमन्वितैः सुवासिनीभिर्नारीभिर्विधवाभिस्तथैव च विष्णोः सुदर्शनं धार्यं वेदवेदान्तगोचरम् इति सौदर्शनं स्तोत्रम् अकरोद् रामदेशिकः। अथ श्री कार्तवीर्य 12 नाम स्तोत्रम्। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यः खलद्वेषी कृतवीर्यसुतो बली सहस्रबाहुः शत्रुघ्नो रक्तवासाधनुर्धरः रक्तगन्धो रक्तमाल्यो
राजा स्मतुरभीष्टदः 12 नामानि कार्तवीर्यस्य यः पठेत् सम्पदस्तत्र जायन्ते जनस्तत्र वशं गतः आनयत्याशु दूरस्थं क्षेमलाभयुतं प्रियं सहस्रबाहुशसरं महितं सचापं रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेत् महाबलविजृम्भितं कार्तवीर्यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत् यन्नामानि महावीर्यश्चार्जुनः कृतवीर्यवान् हैहयाधिपतेः स्तोत्रं सहस्रावृत्तिकारितं वाञ्छितार्थप्रदं नृणां स्वराज्यं सुकृतं यदि अथ सन्तानगोपाल मन्त्रः ॐ देवकीसुत गोविन्द वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गतः अथ श्रीलक्ष्म्यष्टकं यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु यानादिकालतो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मी प्रसीदतु देशतः कालतश्चैव समव्याप्ता च तेन या तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु अनालोच्यापि यज्ञानमीशादन्यत्र सर्वदा समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु अभीष्टदाने भक्तानां कल्पवृक्षा इतातुया सा लक्ष्मीर्मे ददात्विष्टं ऋजुसङ्घसमर्चिता एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादि लभते सर्वान् कामान् वाप्नुयात् वैष्णवेभ्यः प्रदातव्यम् एतत् स्तोत्रं प्रयत्नतः अवैष्णवाय यो दद्यात् मोहात् स ब्रह्महा भवेत्। श्रीवासुदेवार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दान धर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात् न मत्समो यद्यपि पापकर्ता
न त्वत्समोत्थापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्तं पतितं तवाग्रे। अथ श्री सुदर्शन स्तोत्र। श्रीमन्नारायणं देवं ब्रह्मरुद्रादिवन्दितं सर्वलोकनियन्तारं नमामि पुरुषोत्तमं। श्रीमद्रामानुजाचार्य पौत्रस्तत्पादसंश्रितः श्रीरङ्गार्यगुरोः पुत्रः श्रीरामभयदेशिकः श्रीवाधूलकुलोद्भूतस्तपचक्रविधायकं स्तोत्रं सौदर्शनं चक्रे वेदवेदान्तगोचरं पवित्रं च इति प्रोक्तं वेदेषु त्रिषु च स्थितं लोकस्य द्वारमित्येतद् वाक्यं तत्रैव चोदितं चमूषु चेति यद्वाक्यं तत्रोक्तमृचिसाम्नि च मैत्रावरुणशाखायां पठ्यते सुमहात्मभिः चक्रं बिभर्ति ऋग्वेदे खिले सम्यक् प्रकीर्तितम् अथर्वणोपनिषदि हेभिर्वयमिति स्मृतं ऋषिपौष्कलशाखायां प्रतिविष्णो इति ऋतं धृतोर्ध्वपुण्ड्रमिति यत् अथ शाखोदितं हि तत् दक्षिणे त्विति यद्वाक्यं महोपनिषदि स्थितं वषट् इति च यद्वाक्यं कठवल्यां तदीरितं तापनीये तु तं प्राप्तम् इति मन्त्रमुदाहृतं यज्ञोपवीतीत्यारभ्य ये वा शून्यं त इत्यपि सुदर्शनोपनिषदि वेदविद्भिस्तु पठ्यते तस्माद् ब्रह्मणवाक्यं तु श्वेताश्वतरचोदितं तत्रोपवीतादिपञ्च कथ्यते सुमहात्मभिः कात्यायनेति होवाचेति एवं शतपथेरितं तत्रैव कथितं चक्रं द्विभुजे धार्यमित्यपि तत्रैव 10 पर्यायैः कथितं चक्रधारणं देवास इति वाक्यं च तत्रैव परिकथ्यते विवस्वत इति हेतत् वाक्यं तत्रैव संस्थितं चक्रमादा इति वाक्यं स्थितं यद् अथर्वणे तथैव पाञ्चजन्यं च पठ्यते वेदवित्तमैः अग्निनेति तथा वाक्यं तत्रैव परिपठ्यते इत्येवं तप्तचक्रस्य धारणं श्रुतिचोदितं तस्मात् सर्वप्रयत्नेन धार्यं मोक्षफलेप्सुभिः ब्रह्मचारी गृहीवान् प्रस्थ इत्याश्रमैस्तथा ब्राह्मणैः क्षत्रियैर्वैश्यैः शूद्रैश्चापि तथा परैः अनुलोमैर्विलोमैश्च भक्तिश्रद्धासमन्वितैः सुवासिनीभिर्नारीभिर्विधवाभिस्तथैव च विष्णोः सुदर्शनं धार्यं वेदवेदान्तगोचरम् इति सौदर्शनं स्तोत्रम् अकरोद् रामदेशिकः। अथ श्री कार्तवीर्य 12 नाम स्तोत्रम्। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यः खलद्वेषी कृतवीर्यसुतो बली सहस्रबाहुः शत्रुघ्नो रक्तवासाधनुर्धरः रक्तगन्धो रक्तमाल्यो राजा स्मतुरभीष्टदः 12 नामानि कार्तवीर्यस्य यः पठेत् सम्पदस्तत्र जायन्ते जनस्तत्र वशं गतः आनयत्याशु दूरस्थं क्षेमलाभयुतं प्रियं सहस्रबाहुशसरं महितं सचापं
रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेत् महाबलविजृम्भितं कार्तवीर्यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्यश्चार्जुनः कृतवीर्यवान् हैहयाधिपतेः स्तोत्रं सहस्रावृत्तिकारितं वाञ्छितार्थप्रदं नृणां स्वराज्यं सुकृतं यदि। अथ सन्तानगोपाल मन्त्रः। ॐ देवकीसुत गोविन्द वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। अथ श्रीलक्ष्म्यष्टकम्। यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु। यानादिकालतो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मी प्रसीदतु। देशतः कालतश्चैव समव्याप्ता च तेन या तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु। विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु। अनालोच्यापि यज्ज्ञानमीशादन्यत्र सर्वदा समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु। अभीष्टदाने भक्तानां कल्पवृक्षायिता तु या सा लक्ष्मीर्मे ददात्विष्टं ऋजुसङ्घसमर्चिता। एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादि लभते सर्वान् कामान् वाप्नुयात्। वैष्णवेभ्यः प्रदातव्यम् एतत् स्तोत्रं प्रयत्नतः। अवैष्णवाय यो दद्यात् मोहात् स ब्रह्महा भवेत्। श्रीवासुदेवार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दान धर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ श्री सुदर्शन स्तोत्र। श्रीमन्नारायणं देवं ब्रह्मरुद्रादिवन्दितं सर्वलोकनियन्तारं
नमामि पुरुषोत्तमं श्रीमद् रामानुजाचार्य पौत्रस्तत्पादसंश्रितः श्रीरङ्गार्य गुरोः पुत्रः श्रीरामभयदेशिकः श्रीवाधूलकुलोद्भूतस्तपचक्रविधायकं स्तोत्रं सौदर्शनं चक्रे वेदवेदान्तगोचरं पवित्रं च इति प्रोक्तं वेदेषु त्रिषु च स्थितं लोकस्य द्वारमित्येतद् वाक्यं तत्रैव चोदितं चमूषु चेति यद्वाक्यं तत्रोक्तमृचिसाम्नि च मैत्रावरुणशाखायां पठ्यते सुमहात्मभिः चक्रं बिभर्ति त्रिग्वेदे खिले सम्यक् प्रकीर्तितम् अथर्वणोपनिषदि हेभिर्वयमिति स्मृतं ऋषिपौष्कलशाखायां प्रतिविष्णो इति ऋतं धृतोर्ध्वपुण्ड्रमिति यत् अथ शाखोदितं हि तत् दक्षिणे द्वितीयद्वाक्यं महोपनिषदि स्थितं वषट् इति च यद्वाक्यं कठवल्यां तदीरितं तापनीये तु तं प्राप्तम् इति मन्त्रमुदाहृतं यज्ञोपवीतीत्यारभ्य ये वा शून्यं त इत्यपि सुदर्शनोपनिषदि वेदविद्भिस्तु पठ्यते तस्माद् ब्रह्मणवाक्यं तु श्वेताश्वतरचोदितं तत्रोपवीतादिपञ्च कथ्यते सुमहात्मभिः कात्यायनेति होवाचेति एवं शतपथेरितं तत्रैव कथितं चक्रं द्विभुजे धार्यमित्यपि तत्रैव 10 पर्यायैः कथितं चक्रधारणं देवास इति वाक्यं च तत्रैव परिकथ्यते विवस्वत इति हेतद् वाक्यं तत्रैव संस्थितं चक्रमादा इति वाक्यं स्थितं यद् अथर्वणे तथैव पाञ्चजन्यं च पठ्यते वेदवित्तमैः अग्निनेति तथा वाक्यं तत्रैव परिपठ्यते इत्येवं तप्तचक्रस्य धारणं श्रुतिचोदितं तस्मात् सर्वप्रयत्नेन धार्यं मोक्षफलेप्सुभिः ब्रह्मचारी गृहीवान् प्रस्थ इत्याश्रमैस्तथा ब्राह्मणैः क्षत्रियैर्वैश्यैः शूद्रैश्चापि तथा परैः अनुलोमैर्विलोमैश्च भक्तिश्रद्धासमन्वितैः सुवासिनीभिर्नारीभिर्विधवाभिस्तथैव च विष्णोः सुदर्शनं धार्यं वेदवेदान्तगोचरम् इति सौदर्शनं स्तोत्रम् अकरोद् रामदेशिकः। अथ श्री कार्तवीर्य 12 नाम स्तोत्रम्। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यः खलद्वेषी कृतवीर्यसुतो बली सहस्रबाहुः शत्रुघ्नो रक्तवासाधनुर्धरः रक्तगन्धो रक्तमाल्यो राजा स्मतुरभीष्टदः 12 नामानि कार्तवीर्यस्य यः पठेत् सम्पदस्तत्र जायन्ते जनस्तत्र वशं गतः आनयत्याशु दूरस्थं क्षेमलाभयुतं प्रियं सहस्रबाहुशसरं महितं सचापं रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेत् महाबल विजृम्भितं कार्तवीर्यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्यश्चार्जुनः कृतवीर्यवान्
हैहयाधिपतेः स्तोत्रं सहस्रावृत्तिकारितं वाञ्छितार्थप्रदं नृणां स्वराज्यं सुकृतं यदि। अथ सन्तानगोपाल मन्त्रः। ॐ देवकीसुत गोविन्द वासुदेव जगत्पते देहि मे तनयं कृष्ण त्वामहं शरणं गतः। अथ श्रीलक्ष्म्यष्टकं। यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु। यानादिकालतो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मी प्रसीदतु। देशतः कालतश्चैव समव्याप्ता च तेन या तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु। विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु। अनालोच्यापि यज्ञानमीशादन्यत्र सर्वदा समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु। अभीष्टदाने भक्तानां कल्पवृक्षायिता तु या सा लक्ष्मीर्मे ददात्विष्टं ऋजुसङ्घसमर्चिता। एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादि लभते सर्वान् कामान् वाप्नुयात्। वैष्णवेभ्यः प्रदातव्यम् एतत् स्तोत्रं प्रयत्नतः। अवैष्णवाय यो दद्यात् मोहात् स ब्रह्महा भवेत्। श्रीवासुदेवार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दान धर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। अथ श्री सुदर्शन स्तोत्रम्। श्रीमन्नारायणं देवं ब्रह्मरुद्रादिवन्दितं सर्वलोकनियन्तारं नमामि पुरुषोत्तमं। श्रीमद्रामानुजाचार्य पौत्रस्तत्पादसंश्रितः श्रीरङ्गार्य गुरोः पुत्रः श्रीरामभयदेशिकः श्रीवाधूलकुलोद्भूतस्तपचक्रविधायकं स्तोत्रं सौदर्शनं चक्रे
वेदवेदान्तगोचरं पवित्रं च इति प्रोक्तं वेदेषु त्रिषु च स्थितं लोकस्य द्वारमित्येतद् वाक्यं तत्रैव चोदितं चमूषु चेति यद्वाक्यं तत्रोक्तं ऋचिसाम्नि च मैत्रावरुणशाखायां पठ्यते सुमहात्मभिः चक्रं बिभर्ति ऋग्वेदे खिले सम्यक् प्रकीर्तितम् अथर्वणोपनिषदि हेभिर्वयमिति स्मृतं ऋषिपौष्कलशाखायां प्रतिविष्णो इति ऋतं धृतोर्ध्वपुण्ड्रमिति यत् अथ शाखोदितं हि तत् दक्षिणे त्विति यद्वाक्यं महोपनिषदि स्थितं वषट् इति च यद्वाक्यं कठवल्यां तदीरितं तापनीये तु तं प्राप्तम् इति मन्त्रमुदाहृतं यज्ञोपवीतीत्यारभ्य ये वा शून्यं त इत्यपि सुदर्शनोपनिषदि वेदविद्भिस्तु पठ्यते तस्माद् ब्रह्मणवाक्यं तु श्वेताश्वतरचोदितं तत्रोपवीतादिपञ्च कथ्यते सुमहात्मभिः कात्यायनेति होवाचेति एवं शतपथेरितं तत्रैव कथितं चक्रं द्विभुजे धार्यमित्यपि तत्रैव 10 पर्यायैः कथितं चक्रधारणं देवास इति वाक्यं च तत्रैव परिकथ्यते विवस्वत इति हेतत् वाक्यं तत्रैव संस्थितं चक्रमादा इति वाक्यं स्थितं यद् अथर्वणे तथैव पाञ्चजन्यं च पठ्यते वेदवित्तमैः अग्निनेति तथा वाक्यं तत्रैव परिपठ्यते इत्येवं तप्तचक्रस्य धारणं श्रुतिचोदितं तस्मात् सर्वप्रयत्नेन धार्यं मोक्षफलेप्सुभिः ब्रह्मचारी गृहीवान् प्रस्थ इत्याश्रमैस्तथा ब्राह्मणैः क्षत्रियैर्वैश्यैः शूद्रैश्चापि तथा परैः अनुलोमैर्विलोमैश्च भक्तिश्रद्धासमन्वितैः सुवासिनीभिर्नारीभिर्विधवाभिस्तथैव च विष्णोः सुदर्शनं धार्यं वेदवेदान्तगोचरम् इति सौदर्शनं स्तोत्रम् अकरोद् रामदेशिकः। अथ श्री कार्तवीर्य 12 नाम स्तोत्रम्। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यः खलद्वेषी कृतवीर्यसुतो बली सहस्रबाहुः शत्रुघ्नो रक्तवासाधनुर्धरः रक्तगन्धो रक्तमाल्यो राजा स्मतुरभीष्टदः। 12 नामानि कार्तवीर्यस्य यः पठेत् सम्पदस्तत्र जायन्ते जनस्तत्र वशं गतः आनयत्याशु दूरस्थं क्षेमलाभयुतं प्रियं सहस्रबाहुशसरं महितं सचापं रक्ताम्बरं रक्तकिरीटकुण्डलं चोरादिदुष्टभयनाशम् इष्टदं तं ध्यायेत् महाबल विजृम्भितं कार्तवीर्यं यस्य स्मरणमात्रेण सर्वदुःखक्षयो भवेत्। यन्नामानि महावीर्यश्चार्जुनः कृतवीर्यवान् हैहयाधिपतेः स्तोत्रं सहस्रावृत्तिकारितं वाञ्छितार्थप्रदं नृणां स्वराज्यं सुकृतं यदि। अथ सन्तानगोपाल मन्त्रः। ॐ देवकीसुत गोविन्द वासुदेव जगत्पते देहि मे तनयं कृष्ण
त्वामहं शरणं गतः। अथ श्रीलक्ष्म्यष्टकम्। यस्याः कटाक्षमात्रेण ब्रह्मरुद्रेन्द्रपूर्वकाः सुराः स्वीयपदान्यापुः सा लक्ष्मीर्मे प्रसीदतु। यानादिकालतो मुक्ता सर्वदोषविवर्जिता अनाद्यनुग्रहाद् विष्णोः सा लक्ष्मी प्रसीदतु। देशतः कालतश्चैव समव्याप्ता च तेन या तथाप्यनुगुणा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। ब्रह्मादिभ्योऽधिकं पात्रं केशवानुग्रहस्य या जननी सर्वलोकानां सा लक्ष्मीर्मे प्रसीदतु। विश्वोत्पत्तिस्थितिलया यस्या मन्दकटाक्षतः भवन्ति वल्लभा विष्णोः सा लक्ष्मीर्मे प्रसीदतु। यदुपासनया नित्यं भक्तिज्ञानादिकान् गुणान् समाप्नुवन्ति मुनयः सा लक्ष्मीर्मे प्रसीदतु। अनालोच्यापि यज्ज्ञानमीशादन्यत्र सर्वदा समस्तवस्तुविषयं सा लक्ष्मीर्मे प्रसीदतु। अभीष्टदाने भक्तानां कल्पवृक्षायिता तु या सा लक्ष्मीर्मे ददात्विष्टं ऋजुसङ्घसमर्चिता। एतल्लक्ष्म्यष्टकं पुण्यं यः पठेत् भक्तिमान् नरः भक्तिज्ञानादि लभते सर्वान् कामान् वाप्नुयात्। वैष्णवेभ्यः प्रदातव्यम् एतत् स्तोत्रं प्रयत्नतः। अवैष्णवाय यो दद्यात् मोहात् स ब्रह्महा भवेत्। श्रीवासुदेवार्पणमस्तु।